श्री एकाक्षर गणपति कवचम श्री गणेशाय नमः। नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारंभेषु सर्वेषु पूजितो यः सुरेरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मंत्रो मंत्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप् विघ्नेषु देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम्। शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहो मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपति रुदरं मे महोदरः। नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरो मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः।
धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किंचित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तंभनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकम् न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः
नाभिगम्भीर हृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरुः मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसां वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्
तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहो मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरो मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता
न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम। कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः। जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः। वाचं विनायकः पातु कष्टं पातु महोत्कटः। स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः। हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः। हृदयं मे गणपति रुदरं मे महोदरः। नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः। कटिं मे विकटः पातु गुह्यं मे गुहपूजितः। ऊरुः मे पातु कौमारं जानुनी च गणाधिपः। जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः। चरणौ दुर्जयः पातुर्साङ्गं गणनायकः। आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः। दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः। प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः। आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः। नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः। प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः। कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः। ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः। दिवागोक्षीरधवलः पातु नित्यं गजाननः। रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः। पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा। ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः। सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां। धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः।
धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किंचित् त्रिषु लोकेषु विद्यते सर्वपाप विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तंभनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहो मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः
नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरो मे पातु कौमारं जानुनी च गणाधिपः जंघे गजप्रदः पातु गुल्फो मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किंचित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तंभनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदं पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्
तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरुः मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता
न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहो मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपति रुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरो मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां
धर्म चतुर्विधम लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किंचित् त्रिषु लोकेषु विद्यते सर्वपाप विनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तंभनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते सविघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवी दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत् प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदेतद्विधिवद्देव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवी प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तौ प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चरिशिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानं रक्ताम्भोजस्वरूपं लसदरुणसरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तो घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः
हृदयं मे गणपति रुदरं मे महोदरः नाभिगम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरुः मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मे ग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धिशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पौत्रान् सखीस्तथा एकदन्तो वतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठे नियतः शुचिः एककालं द्विकालं वापि भक्तिमान् न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं क्षणमासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघे कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कंठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेश हृदयं नाम कवचं सर्वसिद्धिदम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेव पराय च।